నమస్తే. ఈరోజు భగవద్గీతలోని సాంఖ్యయోగంలో 13వ శ్లోకం నుండి 24వ శ్లోకం వరకు పారాయణ అభ్యాసం చేద్దాం. దేహినోస్మిన్ యథా దేహే. దేహినోస్మిన్ యథా దేహే. కౌమారం యౌవనం జరా. కౌమారం యౌవనం జరా. తథా దేహాంతర ప్రాప్తిః. తథా దేహాంతర ప్రాప్తిః. ధీరస్తత్ర న ముహ్యతి. ధీరస్తత్ర న ముహ్యతి. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తిః ధీరస్తత్ర న ముహ్యతి. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. మాత్రా స్పర్శాస్తు కౌంతేయ. మాత్రా స్పర్శాస్తు కౌంతేయ. శీతోష్ణ సుఖ దుఃఖదాః. శీతోష్ణ సుఖ దుఃఖదాః. ఆగమాపాయినో నిత్యాః. ఆగమాపాయినో నిత్యాః. తాన్ స్థితిక్షస్వ భారత. తాన్ స్థితిక్షస్వ భారత. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాన్ స్థితిక్షస్వ భారత. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాస్తాం స్థితిక్షస్వ భారత. యం హి న వ్యథయంత్యేతే. యం హి న వ్యథయంత్యేతే. పురుషం పురుషర్షభా. పురుషం పురుషర్షభా. సమదుఃఖ సుఖం ధీరం. సమదుఃఖ సుఖం ధీరం. సోమృతత్వాయ కల్పతే. సోమృతత్వాయ కల్పతే. యం హి న వ్యథయంత్యేతే పురుషం పురుషర్షభా సమదుఃఖ సుఖం ధీరం సోమృతత్వాయ కల్పతే. యం హి న వ్యథయంత్యేతే పురుషం పురుషర్షభా సమదుఃఖ సుఖం ధీరం సోమృతత్వాయ కల్పతే. నాసతో విద్యతే భావో. నాసతో విద్యతే భావో. నాభావో విద్యతే సతః. నాభావో విద్యతే సతః. ఉభయోరపి దృష్టోంతః. ఉభయోరపి దృష్టోంతః. త్వనయోస్తత్వదర్శిభిః. త్వనయోస్తత్వదర్శిభిః. నాసతో విద్యతే భావో నాభావో విద్యతే సతః ఉభయోరపి దృష్టోంతః త్వనయోస్తత్వదర్శిభిః. నాసతో విద్యతే భావో నాభావో విద్యతే సతః ఉభయోరపి దృష్టోంతస్త్వనయోస్తత్వదర్శిభిః. అవినాశి తు తద్విద్ధి. అవినాశి తు తద్విద్ధి. येन सर्वमिदं ततम्। येन सर्वमिदं ततं। विनाशमव्ययस्यास्य। विनाशमव्ययस्यास्य। न कश्चित् कर्तुमर्हति। न कश्चित् कर्तुमर्हति। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहाः। अन्तवन्त इमे देहाः। नित्यस्योक्ताः शरीरिणः। नित्यस्योक्ताः शरीरिणः। अनाशिनो प्रमेयस्य। अनाशिनो प्रमेयस्य। तस्माद्युध्यस्व भारत। तस्माद्युध्यस्व भारत। अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः। अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः। अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। य एनं वेत्ति हन्तारं। य एनं वेत्ति हन्तारं। यश्चैनं मन्यते हतम्। यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतो। उभौ तौ न विजानीतो। नायं हन्ति न हन्यते। नायं हन्ति न हन्यते। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतो। नायं हन्ति न हन्यते। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतो। नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित्। न जायते म्रियते वा कदाचित्। नायं भूत्वा भविता वा न भूयः। नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो। अजो नित्यः शाश्वतोऽयं पुराणो। न हन्यते हन्यमाने शरीरे। न हन्यते हन्यमाने शरीरे। न जायते म्रियते वा कदाचित्। नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो। न हन्यते हन्यमाने शरीरे। न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो। न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं। वेदाविनाशिनं नित्यं। ययेनमजमव्ययम्। ययेनमजमव्ययम्। कथं स पुरुषः पार्थ। कथं स पुरुषः पार्थ। कं घातयति हन्तिकम्। कं घातयति हन्तिकम्। वेदाविनाशिनं नित्यं ययेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वेदाविनाशिनं नित्यं ययेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय। वासांसि जीर्णानि यथा विहाय। नवानि गृह्णाति नरोपराणि। नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णानि। तथा शरीराणि विहाय जीर्णानि। अन्यानि संयाति नवानि देहि। अन्यानि संयाति नवानि देहि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। न शोषयति मारुतः। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयम्। अच्छेद्योऽयमदाह्योऽयम्। अक्लेद्यो शोष्य एव च। अक्लेद्यो शोष्य एव च। नित्यः सर्वगतस्थाणुः। नित्यः सर्वगतस्थाणुः। अचलोऽयं सनातनः। अचलोऽयं सनातनः। अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः। अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः। ॐ शान्ति शान्ति शान्तिः। श्रीकृष्णार्पणमस्तु।